समस्तक्लेशनाशाय गोविन्दाय नमो नमः। ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवत महापुराणम् अथ प्रथमस्कन्धः प्रथमोऽध्याय। जन्माद्यस्य यतन्मयादितरतः सार्थेषु विज्ञासराटे तेने ब्रह्महृदायादिकवये मुह्यन्ति यत् सूरया। तेजो वारिमृतां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मः प्रोज्झितकैतवत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः साध्योरिद्यवरुध्यतेऽत्र पृथिवी शुश्रूषुभिस्तत्क्षणात् निगमकल्पतरुर्गलितं फलं सुखमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुका। नैविषे निविषक्षेत्रे ऋषय शौनकादयः क्षत्रं स्वर्गाय लोकाय सहस्रसममाशतः त एकदा तु मुनयः प्रातर्हुतहुताग्नयः सत्कृतं सुतमासीनं पप्रक्षुरिदमादरादे। ऋषयोचुः त्वया खलु पुराणानि सेतिहासानि चानघः आख्यातान्यभिदितानि धर्मशास्त्राणि अन्यतः यानि वेदविदां श्रेष्ठो भगवान् वादरायणः अन्ये च मुनयः सुत परावर विदो विदुः व्यर्थं तं सौम्यं तत्सर्वं ततस्तदनुग्रहादे ब्रूयुस्निग्धस्य शेषस्य गुरवो गुह्यमापितः तत्र तत्रान्दसायुष्मन् भवता युधविनिशितं पुंसामेकान्ततः श्रेयस्तन्न संसितुमर्हसि। प्रायेणाल्पायुषः सभ्यकलावस्मिन् युगे जनाः मन्दासु मन्दमतयो मन्दभाग्यायुपद्रुतः भूरिणि भूरि कर्माणि श्रोतव्यानि विभागशः अत साधोत्र यत्सारं समुद्रेत्यमनीषयः। श्रुतजानासि भद्रं ते भगवान् सात्वतां पति देवक्यां वसुदेवस्य जातो यस्य चिकीर्षयः तन्न शुश्रूषमाणा नरमर्हस्यान्यनुवर्णितुं यस्यावतारभूतानां क्षेमाय च भवाय च आपन्न संस्कृतिं घोरां यन्नाम विवशो गृह्णन् ततः सत्य विमोचेत यद्विवेति स्वयं वयं यत्पादा संश्रया सूता मुनयः प्रसमायनः सत्य पुनः तपु पृष्ठा सोर्धुन्यापोनुसेवया को वा न भगवतस्य पुण्यश्लोक्यद्य कर्मणः शुद्धिकामो न शृणुयाद् यशः कलिमलापहं तस्य कर्माणि दाराणि परिगीतानि शूरिभिः ब्रूहि न श्रद्धधानानां लीलया ददत कलः अथाख्यै हरिर्धीमान्नवतार कथा शुभा लीला विदधत स्वैरमीश्वरस्यात्ममायया वयं तु न वृत्तिप्रियामा उत्तमा श्लोक विक्रमे यशृण्वतां रसज्ञानां साधु साधु पदे पदे कृतवान् किल वीर्याणि सह रामेण केशवः अतिमर्त्यानि भगवान् गूढकपटमानसः कलिमागतमाज्ञाय क्षेत्रेऽस्मिन् वैष्णवे वयम् आशीनां दीर्घशास्त्रेण कथायां सक्षणहारे तं न सन्दर्शितो धात्रा दुस्तरं निस्थितिर्सतां कलिं सत्तहरं पुंसां कर्णधारैवार्णवम् ब्रूहि योगेश्वरे कृष्णे ब्रह्मण्ये धर्मवर्मणि स्वां काष्ठामधुनोपेत धर्मकं शरणं गतः हरि ओं तत्सत् सूत उवाच इति सम्प्रश्न समृष्टो विप्राणां रोमहर्षिणीं प्रतिपूज्य वचस्तेषां प्रवक्तुमुपचक्रमे। सूत उवाच यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातराजाव पुत्रेति तन्मयतया सर्वोऽभिनेदुस्तं सर्वभूतहृदयं मुनिमानतोऽस्मि यस्वानुभावमखिल श्रुतिसारमेकम् अध्यात्मदीपमतिथि शतां तमुन्दं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुं मुनीनां नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयते। मुनय साधु पृष्ठोऽहं भवद्भिर्लोकमङ्गलं यत्कृता कृष्णसम्प्रश्नो येनात्मा सुप्रसीदति स वै पुंसां
पुंसां परो धर्मो यतो भक्तिरधोक्षते अहैतुक्य प्रतिहतायात्मा सम्प्रसीदति वासुदेवे भगवती भक्तियोगः प्रयोजितः जनयत्यासु वैराग्यं ज्ञानं च यदहैतुकं धर्मसोऽनुष्ठितः पुंसा विचक्षेण कथा श्रूयः नोत्पादयेद्यतिरतिं श्रम एव हि केवलं धर्मस्य ह्यपवर्गस्य नार्थोऽर्थाय उपकल्प्यते नार्थस्य धर्मकान्तस्य कामो लाभस्य स्मृता कामस्य नेन्द्रिय प्रीतिर्लाभो जीवेत यावता जीवस्य तत्त्वजिज्ञासा नार्थो यस्येह कर्मभिः वदन्ति तत्त्वविदतस्तत्त्वं यज्ज्ञानमद्वयं ब्रह्मेति परमात्मेति भगवानिति शब्दते तत्श्रद्धाना मुनयो ज्ञानवैराग्ययुक्तयः पश्यन्नात्मनि चात्मानं भक्त्या श्रुतगृहीतयः अत पुंविरदिजदृष्टां वर्णाश्रमविभागशः सुनुष्ठितस्य धर्मस्य संसृद्धिर्हरितोषणं तस्मादेकेन मनसा भगवान् सात्वतां पति श्रोतव्य कृतितव्यश्च ध्येयपूज्यश्च नित्यतः यदनुध्यसिना युक्ता कर्मग्रन्थिनिबन्धनं छिन्दन्ति कोविदास्तस्य को नु कुर्यात् कथारतिं शुश्रूषो श्रद्धानस्य वासुदेव कथारुचि स्यान्महत् सेवया विप्रा पुण्यतीर्थानि सेवनात् शृण्वतां स्वकथां कृष्ण पुण्यश्रवणकीर्तना हृदयस्थो ह्यवत्राणि विदुनोति सुहृत्सतां नष्टप्रायेषु भद्रेषु नित्यं भागवत सेवया भागवत्युत्तमश्लोके भक्तिर्भवति नैष्टिकीः तदा रजस्तमो भावा कामलाभोदयाशये चैतदेयतैरनावृतं स्थितं सत्ये प्रसीदति एवं प्रसन्नमनसो भगवद्भक्तियोगतः भगवत्तत्त्वविज्ञानं मुक्तसङ्गस्य जायते भिद्यते हृदयग्रन्थि छिद्यन्ते सर्वसंशयः क्षीयन्ते चास्य कर्माणि दृष्ट एवात्मनीश्वरे अतो वै कवयो नित्यं भक्तिं परमया मुदा वासुदेवे भगवती कुर्वन्तात्मप्रसादनीं सत्त्वं रजस्तमैति प्रकृतिर्गुणास्तैरे युक्तः परः पुरुष एकैहास्य दत्ते खित्यादये हरिविरिञ्चि हरेति संज्ञा श्रेयांसि तत्र खलु सत्ततनूर्णां स्युः पार्थिवदारुणो धूमस्तस्मादग्नित्रयीमयः तमसस्तुरजसमा सत्त्वं यद् ब्रह्मदर्शनं भेजिरे मुनयो धाग्रे भगवन्तमदोक्षजं सत्त्वं विशुद्धं क्षेमाय कल्पन्ते योनुतान्या मुमुक्षवो घोररूपान् हित्वा भूतपतिनथ नारायण कला शान्ता भजन्ति अनसूयवः रजस्तम प्रकृतया समशीला भजन्ति वहि पितृभूत प्रजेशादिन श्रियैश्वर्य प्रजोत्सवः वासुदेव परा वेदा वासुदेव परामखा वासुदेव परा योगा वासुदेव परा क्रियः वासुदेव परं ज्ञानं वासुदेव परं तपः वासुदेव परो धर्मो वासुदेव परा गतिः स एवेदं ससरजाग्रे भगवानात्ममायया ससद्रूपयः सासौ गुणमय्या गुणो विभो तया विलसितेषु गुणेषु गुणवानिवः अतः प्रविष्टा भानि विज्ञानेन विजृम्भितः यथा वैतो वह्निर्दारुशेखशयोनिषु नानेव भाति विश्वात्मा भूतेषु च तथा पुमान् असौ गुणमयैर्भावैर्भूत सूक्ष्मेन्द्रियात्मभिः स्वनिर्मितेषु निर्विष्टो भुङ्क्ते भूतेषु तद्गुणान् भवति अत्येष सत्येन लोकान् वै लोकभावना लीलावतारनुरतो देवतिर्यं नरादिषु लीलावतारनुरतो देवतिर्यं नरादिषु हरि ओम तत्सदे कृष्ण कन्हैया लाल की भागवत भगवान की उठायन गणपति भगवान की पशुपतिनाथ भगवान की वैदिक सत्य सनातन धर्म की श्री कृष्ण गो